द्यौर्वरिणान्तरिक्षं महित्वा उपस्थे ते देव्यदितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौः पृश्निरक्रमीदसनन्मातरं पुनः पितरं च प्रयन्थुवः। त्रिगुंशद्धाम विराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः। अस्य प्राणादपानत्यन्तश्चरति रोचना व्यख्यन्महिषः सुवः। यत्त्वा क्रुद्धः परोवपमन्युना यदवर्त्य सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि। यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन्। मनो ज्योतिर्जुषतामाज्यं विच्छिन्नै यज्ञगुं समिमं दधातु। बृहस्पतिस्तनुतामिमन्नो विश्वे देवा इह मादयन्ताम्। सप्तते अग्ने समिधः सप्त जिह्वा सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्रा सप्त धात्वा यजन्ति सप्त योनीरापृणस्वा घृतेन। पुनरूर्जा निवर्तस्व पुनरग्न इषायुषा पुनर्नः पाहि विश्वतः। सह रय्या निवर्तस्वाग्ने पिन्वस्व धारया विश्वप्स्निया विश्वतस्परि। लेकः स लेकः सुलेकस्तेन आदित्या आज्यञ्जुषाणा वियन्तु केतः स केतः सुकेतस्तेन आदित्या आज्यञ्जुषाणा वियन्तु विवस्वागुम् अदितिर्देवजूतिस्तेन आदित्या आज्यञ्जुषाणा वियन्तु। मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी। ब्रह्मवर्चसः पितृणागश्रोत्रं चक्षुर्मनः। देवी हिरण्यगर्भिणी देवी प्रसूवरी। सदने सत्यायने सीदा। समुद्रवती सावित्री हनो देवी मह्यङ्गी। महीधरणी महो व्यथिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषिणी। इन्द्रपत्नी व्यापिनी सुरसरिरिह वायुमती जलशयनी श्रियन्धाराजा सत्यन्धोपरिमेदिनी। स्वोपरिधत्तं परिगाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम्। धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। महीं देवीं विष्णुपत्नीमजूर्यां प्रतीचीमेनागुं हविषा यजामः। त्रेधा विष्णुरुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् तच्छ्रोणैतिश्रव इच्छमाना। पुण्यग्श्लोकै यजमानाय कृण्वती। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ तत्सत्। श्रीकृष्णार्पणमस्तु।